स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमरगक्षं चन्द्रचूडं त्रिनेत्रं विधृतवीरभूषं दक्षिणामूर्तिमीडे गणेशभटुकस्तुतारतिसहाय कामान्विता स्मरारिवरविष्टरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभे परिवृता जिसित्तैस्त्रिभिः कदम्बवनमध्यगा त्रिपुरसुन्दरि पातु नः नाद्यन्तु पराधीन स्वाधीन भुवनत्रयः जयति विरतु व्याप्त विश्वकालो विनायकः। तम्यन्ते स्वामीचरण नारायण नारायण तत्त्वैः स्वावयवैः चतुर्भिरनयोः तथान्वया प्राप्ताः। इस चतुर्भिः तत्त्वैः आत्मतत्त्वं विद्यातत्त्वं शिवतत्त्वं सर्वतत्त्वम्। अस्य मते आत्मतत्त्वं भवति मायान्तम् आत्मतत्त्वम् और शक्त्यन्तं भवति मायान्तम् आत्मतत्त्वं शक्त्यन्तं शिवतत्त्व विद्यातत्त्वं शिवयोः भवति सर्वतत्त्वम्। चतुर्थी पंचमे प्रपंचे श्रीपीठ शैलशिखरी परशिवभानोः प्रकाशमानस्य निजशक्तिरश्मिनिकरश्चक्रक्रमदेवतात्वमायातः श्रीपीठशैलशिखरः श्रीपीठः अत्र एकस्तु व्यष्ट्यां श्रीपीठः भवति सहस्रारम् समष्टिचक्रे समष्टिब्रह्माण्डे श्रीपीठ भवति। ये ललिता सहस्रनाम्नां पारायणं कुर्वन्ति तेभ्यः ज्ञायते। श्रीपीठान्तरनिवासिनीं कामपूर्णजकाराच्च श्रीपीठान्तरनिवासिनीं यद्वा तत्र भवति श्रीपीठान्तरनिवासिनीं चतुराज्ञापूषमूलाम् अन्यत् श्रीपीठः भवति केषाञ्चित् मति बद्रिकाश्रमः श्री अस्य प्राचीनम् अविधानं श्रीपीठ वर्तते। तत्र श्रीपीठशैलशिखरे परशिवभानोः परिशिवरूप सूर्यस्य प्रकाशमानस्य निजशक्तिरश्मिनिकरः चक्रक्रमदेवतात्वमायातः यथा उदीयमानः सूर्यः आदौ संहृतरश्मयः भवति तदनन्तरं शनैः शनैः तस्य रश्मीनां प्रसारः भवति। एवमेव प्रकाशमानस्य परशिवभानोः परशिवसूर्यस्य निजशक्तिरश्मिनिकर चक्रक्रमदेवतात्वमायातः शक्तीनां रश्मीनां निकरः समूहः चक्रक्रमदेवतानां देवतारूपेण परिणमन्ति इत्यस्य प्रथमस्याशयः। तत्कथं भवति त्रिकोणकोणे वामे श्रीपूर्णपीठमेतस्मिन् बुद्धिमयी परतेज प्रतिफलितं इतरलिङ्गतां स्यात् इतरलिङ्गतां यातं मध्यत्रिकोणे वामे श्रीपूर्णपीठं बुद्धिमये श्रीपूर्णपीठे परतेजः फलितं तु इतरलिङ्गतां यातः। अस्यास्य त्रिकोणे यथा लक्ष्मीधराचार्यः वदति प्रक्रियायां विपरीतं भवति। अन्यथा तु कामपूर्णजकाराख्य श्रीपीठ इति भवति क्रमः, किन्तु अत्र आदौ श्रीपीठः तदनन्तरं पूर्णगिरिपीठः तदनन्तरं जालन्धरपीठः तदनन्तरं भवति उड्डीषः। प्रक्रियायां विपरीतं भवति। तत्र प्रक्रियायां मध्यमकोणत्रिकोणे वामे श्रीपूर्णपीठं बुद्धिमयी परतेज प्रतिफलितं तु इतरलिङ्गतां। तत्र इतरलिङ्गः रौद्रे भगमालिनी तयोर्मिथुनं क्रियाशक्तिः भगमालिनी रौद्री तस्य उड्डीषपीठः उड्डयनपीठः इति वा रुद्रशक्तिस्वरूपं त्रिवीबीजात्मकं स्तौः त्रिवीबीजात्मकं तदर्थ्यास्ते बुद्धिमये परतेजः फलितं। दक्षिणकोणे हंकृतिरूपी जालन्धरे इति संक्रान्तं दक्षिणरूपी जालन्धरपीठे परधामबाणलिङ्गं संक्रान्ति उपविशेषवशात् अस्य दक्षिणकोणे अहङ्कृतिरूप जालन्धरपीठः भवति।
ज्येष्ठांशः षष्ठीशः ज्ञाना वज्रेश्वरी तयोर्मितनुन्। ज्येष्ठांशः षष्ठीशः ज्येष्ठायांशः ज्येष्ठायांशः षष्ठीशः तत्र ज्ञाना वज्रेश्वरी तयोर्मिथुनं विष्णुर्विद्यांभसि विष्णुर्विष्णुम्भरात्मकम् अस्मिन्नधिवसति मध्यमबीजमयं मध्यमबीज मध्यम कामबीजं कामकोटिबीज कामबीजं पुनरेव कामपीठे तदग्रकोणे स्थिते मनोरूपे प्रतिफलितं तज्ज्योतिः स्वयंभुलिंगं समीरितं सस्तिः। इतर बीज, बाण बीज और स्वयंभुलिंग त्रिपीठम् आरभ्य अत्र विपरीतेन विपरीतक्रमेण निरूपणं भवति। वामांशो मित्रेशः कामेशीच्छा तयोर्मिथुनं ब्रह्मब्राह्मी रूपं बीजात्मकं वसत्यस्मिन्। वामायाः तत्र वामा ज्येष्ठा रौद्री इति रौद्री ज्येष्ठा वामा इति तत्र प्रयोगे विपरीतक्रमेण अत्र निरूपणं क्रियते। वामांशो मित्रेशः कामेशी तत्र कामेश्वरी देवी और इच्छा तयोर्मिथुनम ब्रह्म ब्राह्मी रूपम वेदा भारती रूपम वाग्भव बीजात्मकम वसन्त्यस्मिन्। अस्मिन् वामांशे ब्रह्मा और ब्रह्माणी वाग्भव बीजात्मकम बीजात्मकतया निवसन्ति। इत्थं वामाजंशेर्वागादि बीजवाच्यतां यातैः वामादि युगल रूपा जाता सा मातृकैव पश्यन्ति। सा मातृका वामादि युगल रूपेण जाता वामादि वागादि बीजवाक्यतां जाता वामादि युगल रूपा सा पश्यन्ति। अत्र अस्मिन् वामांशे वाग्भव बीजात्मके मातृका इति मातृका वाग्भव बीजात्मकम् अस्मिन् वसति। इत्थं वामादि युगल रूपा जाता सा मातृकैव पश्यन्ति। वसुयोनिषु अरसीयं वसुयोनिषु स्वदसीयं पुर्यष्टकमष्टार देवता। एवं वामादेर वागादि बीजगतां वाता वामादि युगल रूपा मातृका पश्यन्ति इति रूपेण परिणता। वसुयोनिषु अष्टारकोणे पुर्यष्टकम् अष्टदेवताकारम्। अत्र पुर्यष्टकम् इति अनेन अस्मदादीनां पक्षे तु भवति अविद्या काम कर्म अंतःकरण चतुष्टयं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचतन्मात्रा पंचमहाभूतानि इति आहत्य भवति अष्टपुर्यष्टकम्। काश्मीरकानां क्रमे तिथिश्चित्तं च चैतन्यं चेदनाद्वयमेव च प्राणः कालशरीरं च पुर्यष्टकम् उदाहरतम्। पुर्यष्टकम् अन्तःदशारचक्रे सर्वज्ञाद्याः तदक्षसञ्चाराः अक्षसञ्चाराः अक्षाणा तत्र इन्द्रियव्यापाराणि अक्षसञ्चारास्युः सर्वसिद्धिदाः आद्याः तदक्षविद्याविषया बहिर्दशार्गत मनुकोण शक्तिनिकरः चतुर्दशकमेव तदीयम् अभूत्। द्युत्तरचत्वारिंशत् योनिगतो देवता निकायोऽयम्। अंतर्दशाचक्रे अक्षसंचाराः करणविषयानि अर्थात शब्दस्पर्श रूप रसगंध वचनादानगमन विसर्ग आनंदादयः स्युः सर्वसिद्धिदाः तद्दक्षिणविषयाः बहिर्दशार्गताः। यद्वा अंतर्दशारे अक्षीणि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि और सर्वसिद्धि इत्यादि विषयाः बहिर्दशार्गता विषयाः। मनुकोण शक्तिनिकरः मनुकोणः चतुर्दशकोणे शक्तिनिकरः करणचतुर्दशकमेव तदीयम् अभूत् च। अत्र एवं विचारणीयं यत् एतेषां क्रमे ये नित्याषोडशी कारणवादौ और यत् नित्याषोडशी कारणवादौ अंतःकरणचतुष्टयं स्वीक्रियते। काश्मीरकादिवत् अंतःकरणत्रिदयं नास्ति। मनुकोण शक्तिनिकरः करणचतुर्दशकम् एव तदीयम् अभूत्। द्युत्तरचत्वारिंशत् योनिगतो देवतानिकायोऽयम्। मध्यमया
नववरैः विद्याननयुगात्मकैरविव्याप्तः अष्टकमनयोरिष्टं प्रकृतीनाम् अष्टपत्रशक्तितया अष्टकम् अयोनिरिष्टं प्रकृतीनाम् अष्टपत्रशक्तितया अष्टविधा प्रकृतिर्भवति भूमिरादो नलो वायु मुं खं मनो बुद्धिरेव च अहङ्कारितीयं मे भिन्ना प्रकृतिरष्टदा अन्नधा प्रकृतीनाम् अष्टपत्रशक्तितया एतद्विकारजातं संजातं नृपपत्रदेवताकारम् नृपचतुर्दश नृपः तेषां देवताकारतया एतद्विकारम् अणिमादिगुणनिकायः तयोरेव धातुसमुदायः एभ्यः एव अणिमादिगुणनिकाय अणिमादि अष्ट सिद्धीनां निकायः प्रकार निकायः तयोरेव धातुसमुदायः तयोः अणिमादि गुणनिकाययोः तयोरेव धातुसमुदाय तयोरेव त्वदसर्ग मज्जा त्वदसर्ग मज्जा त्वदसर्ग मज्जा शुक्ल अस्ति मज्जा और शुक्ल मज्जा शुक्ल अस्ति मज्जा शुक्ल एवं भवति धातु समुदायः मुद्रामयी च स्थावरी चतुरस्त्रमयी वसत्यस्मिन् अणिमादिसिद्धयः तदनन्तरं ये ब्रह्मादि अष्टकं धातु समुदायः तदनन्तरं मुद्रा दशमुद्रायाः दशमुद्रात्मिका विरद कलादल कमल जितयगतं शक्तिरश्मचक्रमिदं विद्यात्मकैः विरद कला कमल दुर्ग कला दुर्ग कला मन्ये द्विदल कला भवति आज्ञाचक्रस्य आधार नवचक्री भावमागतं शिवयोः तन्मध्यचार चतुरा मुद्रात्वं प्राप्य मोदनात् संवित् तन्नाद शक्ति नवकम् एवं आधार नवकं मननयोः नवचक्री भावमागतं शिवयोः शिव पार्वती सामरस्य अखंड सामरस्य आधारादि नवचक्रेषु मनयो अनयोः चक्री भावमागतः चक्री नाम चक्रम अस्ति इति चक्री तन्मध्याचार चतुरा मुद्रात्वं वाप्य निर्वाण नवचक्रेषु मुद्रात्वं प्रापमोदनात् संवित् मुद्रात्वं प्राप्य तन्मध्यचार चतुराः आधार नवक अंतराले संचारे ये चतुराः सन्ति ते मुद्रात्वं प्रापा मोदनात् मुद्रा सा संवित् मुद्रारूपेण परिणता तन्नाद शक्ति नवकं तस्य नादः शक्ति नवकं नवचक्रेश्वरी रूपमापन्नं विद्यारण युग्म नवकं विद्यायाः नव वर्णाः तद्विद्यानवकरूपतो विततं विद्यायाः युग्म नवकम् अष्टादश यद्वा विद्यायाः युग्मकनवं तद्विद्या नवकरूपतो विततं नवचक्रवासिनीनां भासां प्रकटादियोगिनीनां च तासां इव चक्राणां चतुराम्नायादिरूपता ज्ञेया एवं पंचमे पटले बिंदु इत्यस्मात् आधार नवक इत्यादीनां चक्रवद्दल्ली गणनं गतम् अभवत् चतुराम्नायादि रूपता ज्ञेया नवचक्र नवनाद रूपेण विद्यानवक रूपेण नवचक्र निवासिनीनां प्रकटादियोगिनीनां चक्राणां चतुराम्नायादि रूपता ज्ञेया अत्र चतुराम्नाय इति पूर्वाम्नाय पश्चिमाम्नाय उत्तराम्नाय दक्षिणाम्नाय इति अभिप्रेयम् तदनादिबोधरूपं परमानंदात्मकं परम ज्योतिः स्फुरति यदा स्वात्मानं विविरिष्टं
विद्यया अनया अभिलषेत। अनादिभूत रूप परमानंदात्मक परम ज्योति ही यदा स्वात्मानो स्फुरति स्वात्माभेदेन स्फुरति तो विद्यया अनया अभिलषेत। अनया विद्यया तस्य स्वात्माभेदेन प्रत्यवमर्शम विमर्शम अभिलषेत। तदनुत्तर स्फुरत्ताकारः स्वात्मीयतत्व विमृष्टा परमशिवो गुरुश्च गुरुराद्यश्चर्यानाथा पर अभिधानधरः। तो अपर विधो परमशिवो गुरुराद्याः चर्यानाथा परा अभिधानधरः। परमशिवः अत्र किं भवति आदिगुरुः। तस् आदिगुरुः भवति चर्या श्री विद्यानंदनाथात्मक चर्यानंद नाथ एव आदिगुरुः। विद्यानां सर्वासां भिन्नस्रोतः परम्पराकाणां वारिधिरिव सरितां पुण्यतमो भवति यत्र संभेदः। अस्मिन् भवति विद्यया अनादिबोधि परमानंदात्मकी परम ज्योतिषी विद्यानां भिन्न स्रोतः परंपराकाणां ये भिन्न स्रोतः भवन्ति दश पंच स्रोतांसि और दशवाः। तंत्रालोकरीत्या स्रोतः नाम ये आगमशास्त्रस्य स्रोतांसि आगमशास्त्रं कुतस्मात् निष्पन्नं तस्य नाम भवति स्रोतः। स्रोतः पंचस्रोतांसि सन्ति। पंचस्रोताः आधारणवक भिन्न स्रोत परंपरागाणां वारिधिरिव सरितां पुण्यतमो भवति यत्र संवेदः। क्व बिन्दवी चक्रे भिन्नः स एव यातः कामैषी त्वं विमर्शभागेन। स एव अर्थात चर्यानंदनाथः इति अपरपर्यायः अनादिबोधः परमानंदात्मकं यः परमज्योतिस्वरूपः परमेश्वरः स एव कामेशीत्वं विमर्शभागेन कामेशीत्वं यातः। तस्मिन्नेव तेन कामेश्वरी स अर्धमृगलमिवाभूत् तद्वेदिक उपनिषत्सु स एकाकी नारमत द्वितीयमैक्षत इत्यादि रीत्या कामेशीत्वं स यातः स्वविमर्शभागेन। प्रकाशात्मको पुरुषास्तु प्रकाश एव विमर्शांशेन स कामेशी भावं प्राप्तः। शक्तिः शास्त्र निरंकुश विभवं वेदेव वारिधिं रुन्धे। सा अस्य शक्तिः यस्य विभवं निरंकुशम् अर्थात केनापि संकोचयितुं न शक्यते। सविषवः शक्ति से निरंकुश विभवम वेलेव वारिधिं वृंदे। सा शक्ति यथा वेला समुद्रम तस्य तटेन तस्य वारिधिः वेलया तटेन रुद्धं भवति परिच्छिन्नं भवति एवमेव स्वप्रकाशात्मनः प्रत्यवमर्शात्मा या शक्तिः सा शक्तिः तस्य निरंकुश विभवं परमेश्वरस्य बेलैव वारिधिं रुन्धे अर्थात तस्य विभवे किंचित संकोचम करोति अर्थात तम वारिधिं रुन्धे तस्य निरंकुश वेला वत् तस्य परिच्छिन्नस्तु। कृतज्ञ समये विद्या माद्यामास्यै विमर्शरूपिण्यै ओड्यानपीठ निलयश्चर्यानन्नाथो अधिदेवतैः देवेशः। कृतयुग समये तो ये यद्यपि देशकाला परिचिन्नः भगवान प्रकाशात्मा परमेश्वरः सकृतयुगे आद्या विद्यायाः विमर्शरूपिण्याः ओड्यानपीठे स्थितः चर्यानन्दनाथः चर्यानन्दवेशः। तच्चर्यानन्दनाथ एव चर्यानन्द। कृतयुगसमये चर्यानन्दः एतन्निरोधजन्या मुक्तिर्जन्तो स एव संसारः। तदा तत्र यद्विरोधः भवति तेन मोक्षः भवति और यत्र मोक्षः न भवति निरोधः न भवति तेन संसरणम्।
संसारस्य च मुक्ति सरणिं शरणं प्रयामि तच्चरणम्। तो श्री विद्यानंदनाथात्मक चर्यानंदनाथ इति नामधेयः सिद्धः कृतयुगे अभूत्। कृतयुगे कृतयुगे उद्यानपीठनिलयः चर्यानाथो अधिदेवता वेशः। एतन्निरोधन्यामुक्तिर्जन्तो स एव संसारः। अस्य अनेन यद् निरुध्यते तदानीं जन्तुः मुक्तः भवति। यदानीं प्रसरोन्मेषदशायां जन्तोः संसरणं भवति। संसारस्य च मुक्तेः सरणिं शरणं प्रयामि तच्चरणम्। सेयं स्वीयैर्भिन्नान् गुरून् गुणैः षष्टमित्रसंज्ञादीन् अनुग्रहीत अमीशां ज्येष्ठो ज्येष्ठलौहित ज्येष्ठौलिहेतुरोड्डीशः। स एव गुरुः स्वयं सात्मानं गुरुत्रयरूपेण गुणैः षष्टमित्रसंज्ञादीन्, षष्टीशानंदनाथ, मित्रेशानंदनाथ और उड्डीशानंदनाथ एवं त्रिप्रकार आत्मानं त्रेधा विभजति। अनुग्रहीतम् अमीशां, तत्र अनुग्रह, तत्र त्रेधा विभाग हेतु किम्? अनुग्रह। ज्येष्ठो ज्येष्ठौलि हेतुरोड्डीशः। ज्येष्ठः एव ज्येष्ठत्वात् उड्डीश इति नामधेयः भवति। क्रोधमुनिचिद्रूपस्त्रेतायुगनायको वन्त्यबीजपतिः। क्रोधमुनिः दुर्वासा चिद्रूपः त्रेतायुगस्य नायकः। क्रोधदुर्वासा त्रेतायाः आरम्भे अभूत्। अन्त्यबीजपतिः सतत्व तनुर्भगमाला भरता श्रीपूर्णशैलपीठगतः। क्रोधमुनि सत्व तनुर्भगमाला भरता। ये अत्र भगमाला भवति कामेश्वरी भगमालिनी नित्यपीर्ण, कामेश्वरी वज्रेश्वरी महाभगमालिनी। तो महाभगमालिन्याः भरता अर्थात् रुद्ररूपः श्रीपूर्णशैलपीठगतः भवति क्रोधमुनि। सुब्रह्मण्यो मध्य षष्ठीशो मध्यमौलिकर्ता च प्राणात्मा वज्रेशी नाथ श्रीकामराज बीजपतिः। जालंधरपीठस्थो द्वापरयुगनायको रजोरूपः श्रीकंठो मित्रेशो नाथ मित्रेशो ना कामेश्वरी मनः कामः। श्री कामरूपनिलयो विषयमयो वाग्भवाक्षराधिपतिः बालो बाललौलिकरः कलियुगकालप्रभुस्तमो मूर्तिः नाथे देवी पुनः ज्योतिः परिस्पन्दः प्रपंच परमार्थः। कामरूपनिलये विषयमये वाग्भवाक्षरापति या वाग्भवाक्षराणि ककारे कारीकार लकारादि प्रस्तराणाम् अधिपतिः। बालः बालौलिककरः बालकः चंचलः बालकः कलियुग श्री कामरूपनिलयो विषयमतो बाग्भवाक्षराधिपतिः इति द्वितीयं वारम् आवृत्तम्। कामरूपनिलयः विषयमयो बाग्भवाक्षराधिपतिः बालो बालौलिकरः कलियुगकालप्रभुस्तमोमूर्तिः। कलियुगे भवति मितेशानन्दनाथः और नाथैरेवैः परज्योतिपरिस्पन्दः प्रपञ्चपरमार्थ। एवैः नाथैः अर्थात् नाथात्मना नाथरूपेण परमज्योतिषः परिस्पन्दः भवति। प्रपंच परमार्थरूप परमज्योतिषः स्पन्दनं भवति। अस्य नाम भवति दिव्यौघः। दिव्यौघोऽयं कथितः सेव्यः श्रीवामकेश्वरी देव्या। ये वामकेश्वरी देवी वामकेश्वर तंत्रानुसारी अस्य दिव्यौघानां स्वरूपं निर्णीतम्। मित्रेश नाथमात्रे कलियुगसन्धौ निलीय निवसन्तीं विद्याम् आद्यामेनां रूपा मुद्रा युगादितः प्रापत्।
युगादितः युगस्य कलियुगस्य यद्वा द्वापरस्य आदितः प्राप्त प्रापत यदन्यलब्धपूर्वा विद्यामेषां युगातिगोलिवे तत्तन्नाम्ना प्रसिद्धं संतानमिदं हि सर्वकालेषु। तो यद अनन्यलब्धपूर्वा विद्या युगादितः प्राप्यते तत्तन्नामा प्रसिद्धं संतानमिदं हि सर्वकालेषु। तदनुमुनिः कलशभवः ताभ्यां कंकालतापवात्। कलौ सर्वकालेषु अनन्यलब्धपूर्वा विद्या युगादितो लेवे। अनन्यलब्धपूर्वा यद अन्येन केनचित् तन्नाम्ना प्रथितं संतानमिदं हि सर्वकालेषु। अन्येन केनापि प्रकारेण ये विद्या प्राप्तुं न शक्यते। युगस्य आदौ ये विद्या युगादितः अनया विद्या शाखावश्यति अन्येन तत्तन्नाम्ना प्रसिद्धं संतानमिदं हि सर्वकालेषु। यदनन्यलब्धपूर्वा विद्यामेषां युगादितो लेवे तत्तन्नामा प्रसिद्धं संतानमिदं हि सर्वकालेषु। तदनुमुनि कलशभवः तदा ताभ्यां तत्र विद्याया लोपामुद्रमित्रेशनाथ नाथाभ्यां मित्रेशनाथ और लोपामुद्रा इत्यनयोः येषां संतानरूपेण कंकालतापसाचार्यः संजातः। तस्मात् कंकालतापसाचार्यस्य शिष्यः धर्माचार्यः अभूत्। लघुनुति वररचना विदित विज्ञानः। लघुनिति वररचनादि लघुनुति वररचना विदित विज्ञानः। धर्माचार्यः कंकालतापसाचार्यस्य धर्माचार्यः शिष्यः अभूत्। और तस्मात् योगीराट् योगेशी मुक्तकेशिनी नाम। कंकालतापसाचार्यात् धर्माचार्यः। धर्माचार्यात् योगेशी मुक्तकेशिनी नाम। दीपक नाम। तस्मादपि योगिवरात् योगेशी मुक्तकेशिनी नाम। अस्य परंपरा एवं भवति। मित्रेशानंदनाथात् अगस्त्यः लोपामुद्रा तेभ्यः भवति कंकालतापसाचार्यः। कंकालतापसाचार्यस्य शिष्यः धर्माचार्यः। धर्माचार्यस्य लघुनुति विरचना विद्विज्ञान। लघुनुति भवति लघुस्तवनम्। लघुस्तुति इत्यस्य कर्ता धर्माचार्यः कंकालतापसाचार्यस्य शिष्यः। और किंतु सः
आम्। तदनु कलशहोस्ताभ्यां कङ्कारतावसाचार्यः सदाशिवः प्रकाशात्मा शिवः देवी सर्वात्मिका। तदनन्तरं तदनन्तरम् अभूत् मित्रेशानन्दनाथः। मित्रेशानन्दनाथात् कङ्कालतावसाचार्यः। तदनन्तरं धर्माचार्यः। धनुनुतिवररचनविदितविज्ञानः लघुनुतिवररचनविद्धर्माचार्यः। एक लघुस्तोत्र एक ये सूत्रं वर्तते लघुस्तवी तस्य कर्तृत्वं धर्माचार्यस्य मन्यते। तस्मादपि योगीवरात् योगिवरात् योगीशी मुक्तकेशिनी नाम धर्माचार्यः। तस्मात् मुक्तकेशिनी नाम योगी नानापद नाम सहितो दीपनाथ स्वसंपदे दीपः। मुक्तकेशिनी योगिन्याः शिष्यः दीपकलानाथः अभूत्। विद्याम् अवाप तस्या योगिन्या विमलबोधभागिन्या एतैः शिवांशभूतैः सिद्धौघः षड्भिरासीत् गुरुभिः। दीपकनाथस्य सुतो विद्यां तस्मादवाप जिष्णु नामक दीपकनाथस्य पुत्रः। तस्माद् विद्याम् अवाप। अत्र विद्या नाम आदिविद्याम् अवाप। अथ मातृगुप्तदेवस्तस्मात् तदस्मात् च तेजसो देवः। तस्मात् मनोजदेवनाथः कल्याणयोगिवरः परमानन्दनाथः आनन्दनाथः एवं परंपरया त्रिलोचनेशः दक्षिणसन्तान एतस्मात् देवेशो मारीजबाधाख्यविषयविदितयशाः। तस्माच्च मारीजबाधाख्यविषयविदितयशाः। मारीजबाधः इति कश्चित् देवो मारीजबाधाख्यविषयविदितः। मारीजः किं भवति? मारीजबाधा वारिजवायव्य संप्रति संतति योजित जननाथ अहमस्मि पंचमः पुरुषः। अहम नाम ये अमृतानंदनाथः ग्रंथकर्ता पंचमः पुरुषः भवति। एतैर्नाथैरुदितो मानवोघौ मानवोत्तमैरर्क्यः सर्वेषां तु गुरूणां गोप्यं पूज्य नाम सामयिकाम्। तो एतेभ्यः मानवोघः और गुरूणां गोप्यं तत्पूज्य नाम समयिकाम्। गुरु वक्त्र पात्र गम्यम न पुस्तके लोचनाम अवलेख्यम। गुरुवक्त्रादेव तत्प्राप्त तस्य गुरूणां नाम ज्ञायते। पुस्तके लोकनाम अवलेख्यम गुरुर्नाम न भवति। एतेषां मोघानामिव गांगानां तमोहम तृतयानाम् एत् गुरुः दिव्योग मानवोह एतेषां गुणत्रयाणाम् अहम तृतीयोऽस्मि। अर्थात ग्रंथकर्ता अमृतानंदनाथः स्वात्मानम् एवं ज्ञापयति। अमृतानंद योगी एतेषां वागादि त्रितयमयं वन्यं विद्यावतार सोपानम्। एतत् त्रितय समष्टिं गुरुनाथस्य पादुका त्रितयम्। वागादि त्रितयमयं विद्यायाः अवतार सोपानं विद्या एषां क्रमेण मित्रे श्री विद्यानंदनाथ प्रकाशानंदनाथ श्री विद्यानंदनाथ मित्रे षष्ठीशानंदनाथ उज्जीशानंदनाथ षष्ठीशानंदनाथ और मित्रेशानंदनाथ इति क्रमेण गुरूणां विद्यायाः अवतार सोपानं भवति। एतत् तृतीय समष्टिं गुरुनाथस्य पादुका त्रितयम्। तृतयानां समष्टिः भवति गुरूणां पादुकाया समष्टि पादुका। तो शीत श्रवण मिष्टरूपं तुर्यं वागादिमयदया वेद्यं तद्भवति शीत तर्ह्येव प्रातः स्मरणादौ उच्यते। वंदे गुरुपदद्वन्द्वं अवाङ्मनसगोचरं रक्तशुक्लप्रभामिश्रम् अतर्क्यं त्रैपुरं महा। रक्तशुक्लप्रभामिश्रम् अतर्क्यं त्रैपुरं महा।
सुभगत्वसुधा रसोदयाय स्वगुरुरूपाय विशेषशेषभाजाः निजमानसमन्दरादमतनाद अमृतानन्दसुधी सुधीरयुगमसिन्धुं। तो अमृतानन्दनाथेन स्तुतिन स्ववनाधीयस्तीति अयुगमसिन्धुम् अयुगमसिन्धुं अद्वैतसिन्धुं निरमत्य सुभगत्वसुधासार उदयाय स्वगुरुरूपाय तत्र अमृतानन्दरूपी सिन्धुं निरमत्य एतत् नाथपादुकारूप श्रवणमिष्टरूपं नाथपादुकारूपं ये अमृतम् उद्धृतम्। तो ये ग्रंथ परिचयः समाप्तः। चिद्विलासः अपि अध्येयं। चिद्विलासः अतीव ये श्रीविद्योपासनां कुर्वन्ति तेषाम् अतीव देवेन्द्र मिश्र जी सन्ति किम्? मोदनी सर्वेभ्यः सम्यक् श्रूयते। किञ्चित् व्यवहितं वर्तते। प्रकाश शिवमूर्तिरेकिका तत्विमर्शतनुरेकिका तयोः सामरस्य वपुरिष्यते परा पादुका परशिवात्मनो गुरोः। तो यथा बाह्यपूजा पूजनादौ सर्वादौ गुरोः पादुकायाः स्मरणं भवति तद्वदेव अन्तर्यागीपि सर्वादौ गुरुपूर्तेः अर्चनं भवति। किन्तु अत्र गुरुः गुरुपादुका किं परशिवात्मनो गुरोः सामरस्य वपुः प्रकाश विमर्श सामरस्य रूपिणी गुरुपादुकायाः चिन्तनं क्रियते। तो शिवमूर्तिः एकः स्वप्रकाश शरीरः तस्य प्रत्यवमर्शात्मा तस्य एकिका यदि विमर्शतनुः विमर्शशरीरः प्रकाशविमर्शयोः सामरस्य रूपिणी परापादुका शिवात्मनो गुरोः परशिवात्मनो गुरु अर्थात् परशिवस्य आत्मनः और गुरोः ऐक्य विभावनम् एव भवति गुरुपादुका स्मरणम्। चित्रभानुशशिभानुपूर्वक त्रिभेदनियतेषु वस्तुषु अग्नि शशि सूर्य एतेषां त्रिदयानां नियतेषु वस्तुषु तत्तदात्मकतया यद् विमर्शनं तत्समष्टि गुरुपादुका जपः। प्रकाश विमर्श अर्थात् रक्त शुक्ल प्रभा मिश्रम रक्त और शुक्ल उभयोः मिश्रण रूप वस्तुषु समष्टि गुरुपादुका रूप जपः भवति। एतेषां विमर्शनम् एतेन त्रिकेन संपूर्णं यत्किमपि वस्तु जातं वर्तते तत्सर्वं व्याप्तमस्ति अस्य प्रत्यववर्षः समष्टि गुरुपादुका जपः। तीर्थमद्वयसुधारसोदधेर् स्वः भूते श्रीविद्योपासकेन चतुर्विंशतिघटिकायां सायं कालम् आरभ्य प्रातरान्तं प्रातः कालम् आरभ्य सायान्तं यत्किमपि क्रियते तत्सर्वस्तस्य पारमार्थिकं रहस्यम् अत्र प्रस्तौति अमृतानन्दयोगी। चिद्विलासः अमृतानन्दयोगी कृतिरेव मन्यते। प्रातःकाल प्रातःस्मरणं गुरुपादुकास्मरणं किं भवति इति उक्त्वा तदनन्तरं स्नानम्। अद्वयतीर्थमद्वयसुधारसोदधिर्वारितं ऋजविमर्शवेलया आणवादिमलमोचनोचितं स्नानमत्र विधिना निमज्जनम्। अद्वयसुधारसस्य निजविमर्शवेलया वारितम्। अद्वयसुधारस अद्वये तत्र देशतः कालतः वस्तुतः परिच्छेदः न भवति किन्तु निजविमर्शवेलया विमर्श तटेन अद्वयसुधायाः रसः यथा परिशील्यते तस्मिन् रसे तस्मिन् तीर्थे आणवादिमलमोचनोचितम्। आणवमलम् और द्वितीयं भवति मायीयं तृतीयं भवति कार्मणं मलं तेषां मोचनं भवति स्नानमत्र विधिना निमज्जनम्। तत्र बिर्जलाभ्यां तु लौकिकं एवं जले अवधाहनम् एव स्नानं न भवति। जल अस्मिन् आनन्द अद्वयसुधारसस्य महोदधे मलानां मोचनाय यत् स्नानं क्रियते तद् भवति परमार्थतः स्नानम्।
सा निशा सकललोकमोहिनी वासरस्तखलु सर्वबोधकः सामरस्यमिह सन्धिरेतयोः श्रीपरैव ननु सान्ध्यदेवता स्नानं जातं प्रातस्मरणं जातं प्रातस्मरणानन्तरं एतेषां सर्वत्र भगवतः व्यापकत्वम् गुरुपादुकायाः प्रकाश मिश्र और शुक्ल मिश्र प्रभा एभ्यः सम्पूर्णम् अधिष्ठितम् इति अस्य भावना कृतं। तदनन्तरम् अद्वयसुधारसे आणवादिमलमोचनाय निमज्जनं स्नानं क्रियते। स्नानानन्तरं भवति सन्ध्या। स्नानानन्तरं भवति सन्ध्या। सन्ध्या नाम तत्र दिवसः भवति सकललोकमोहिनी निशा। यस्यां जागर्ति संयम या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्मिन् यस्यां सा निशा पश्यतो मुनेः। यश्याम जागृति भूतानि सा निशा पश्यति। सा निशा पश्यतो मुनेः। यह यस्मिन् जागर्ति भूतानि सा निशा पश्यतो मुनेः। सा निशा सकललोकमोहिनी। निशा नाम यत्र सर्वो जनाः प्रमत्तः शेते आत्मतत्त्वपराङ्मुखाः अविद्याकामकर्म सन्ततिम् अनुसरति सा भवति निशा। वासरः स खलु सर्वबोधकः। वासरः किं? यत्र सर्वत्र बोधमयः स्वप्रकाशात्मना परमेश्वरस्य अभ्युपगमः भवति तस्य नाम वासरः। एतयोः सकललोकमोहिनी निशायाः सर्वबोधकस्य दिवसः तयोः एतयोः सन्धि सामरस्यम् एव भवति सान्ध्यदेवता। यद् प्रातः सन्ध्याया उपासनं क्रियते तत्र श्रीपरा एव परा भगवती एव सन्ध्यास्थानीयं। परायाः उपकृताः अनुग्रहीताः सर्वबोधकं दिवसं तस्य सकृद्दिवा भवति इति उपनिषत्सु लिखितं। सकृद्दिवा भवति। ब्रह्मज्ञः यदा पुरा ये कथ्यते कि कस्यचित् राज्ये सूर्यास्तं न भवति एवं ब्रह्मज्ञानामपि कृते सूर्यास्तं न भवति तस्य सकृद्दिवा भवति। तस्य ईदृशः दिवसः और तादृशी रात्रिः अनयोः सन्ध्यस्थाने आविर्भवति पराम्बिका भगवती। सा परा सान्ध्यदेवता। सान्ध्यदेवता सन्धिस्थाने यस्याः देवतायाः विमर्शः क्रियते अनुसन्धानादिकं यद्वा आराधना क्रियते सा पराम्बा एव। स्वप्रकाश शिव एव भास्करः। सन्ध्याकाले यत्किमपि क्रियते सूर्य उपस्थानम् अर्घ्यादिदानं तो तत्र यः सूर्यः एवं लक्षणायां सन्ध्यायां यः सूर्यः उदयति स भवति स्वप्रकाश शिव एव भास्करः। स्वप्रकाशः परमेश्वरः एव सूर्यात्मना उदेति तद्विमर्श विभवा मरीचयः। तस्य प्रकाशस्य विमर्शरश्मयः मरीचय एव तस्य मण्डलं भवति। यैः स भासयति वेद्यमण्डलं सम्पूर्णप्रमेयजातं येन परमेश्वरेण भासते तस्य यत् भासति तस्य न येन भासति येन तस्य भासयति वीर्यमण्डलस्य अवभासके अहन्तया पूजनम् अहन्तया मतिः पूजनम्। तत्पापाभेदेन तस्य सम्पूर्णवीर्यजातं सम्पूर्ण प्रमेयजातस्य अवभासके स्वात्माभेदेन अभ्युपगमः भवति पूजनम्। चिद्विलासमयभित्तिभावितं ज्ञानदीपविगलत्तमो गुणम् आत्मतत्त्वमिह यागमण्डपं तस्य पूजनविधानमर्चनम्। चिद्विलासमयभित्तिभावितं चिद्विलासभित्तौ यद् ज्ञानदीपेन तमोगुणस्य विगलनम् अवसरणं तमः यदानीम् अपगच्छति ज्ञानदीपस्य प्रज्वालनेन तदानीं चिद्विलासमयभित्तिः प्रतीयते। तस्यां चिद्विलासमयभित्ति इत्यस्मिन् भित्तौ यत् भावितम् आत्मतत्त्वम् आत्मतत्त्वमिह यागमण्डपम् आत्मतत्त्वं
यागमण्डपं तत्र तस्य पूजन विधानमर्जनम् तस्य आत्मतत्त्वम् इव अत्र भवति यागमण्डपम् आत्मतत्त्वं भवति मतान्तरे आत्मतत्त्वं मायान्तं भवति पृथिवीमारभ्य मायापर्यन्तं भवति आत्मतत्त्वम् आत्मतत्त्वं यागमण्डपम् यद्वा पृथिवीमारभ्य पुरुषपर्यन्तं भवति आत्मतत्त्वं तद्भवति यागमण्डपं तस्य भूजनमविधानमर्जनम् तस्य तत्र पूजनविधानमर्जनम् अत्र तस्य पूजनम् इति स्थाने विंशतितमे श्लोके तत्र पूजनविधानमण्डलं नो चेत् यागमण्डपे मण्डपे किमपि देवतायाः प्रतिष्ठानं मण्डलादिकं विलिख्य तस्य पूजनं क्रियते मण्डलस्य यागमण्डपस्य पूजनं न भवति अत एव आत्मतत्त्वम् इह यागमण्डपं तत्र पूजनविधानम् आत्मतत्त्वे आत्मतत्त्वरूप यागमण्डपे विद्या शिवतत्त्वयोः पूजनं विधिपूर्वकम् अर्चनं भवति तत्र बाह्यं किमपि नास्ति बाह्यं किमपि गुरु उपसदनं गुरोः स्मरणम् और गुरोः स्मरणं स्नान संध्या तत्सर्वं केवलं विमर्शात्मकम् एव सर्वं भवति वेदलक्षण विपक्ष संकटात् तारणं परं यहात्मरक्षणं संविदात्मकतया विमर्शनं बन्धनं भवति सर्वतो दिशं तदनन्तरं संध्यादिकं समाप्य यथा प्रोक्तं तत्र ललितासहस्रनामसु तत्र स्नानं विधिवत् स्नानं कृत्वा यागमण्डपं गच्छेत् तत्र स्नानम् एवं विधां स्नानं कृत्वा एवं विधां सन्ध्यामुपास्य भेदलक्षण विपक्ष संकटात् भेदलक्षण विपक्षः अर्थात भेदापादक विघ्नानां निस्तारणं भवति परममि आत्मरक्षणम् अत्र यागमण्डपं प्रविशन् पार्ष्णिघातेन क्रियते वामाङ्गसङ्कोचपूर्वकं यथा वाममङ्गे तत्र क्रूदृष्ट्यवलोकनेन पार्ष्णिघात छोटिकादित्यादिदानेन भौम अन्तरिक्ष विघ्नानाम् अपसरणं भवति एते विघ्नाः भेदलक्षणविपक्तसङ्कटात् भेदलक्षणम् उत्पादयन्ति तादृशान् विघ्नान् निस्तारय और आत्मलक्षणं संविदात्मकतया विमर्शनं बन्धनं भवति सर्वतो तदनन्तरं दिन्दनं दिग्बन्धदेवतास्तुत्वं चोटिकादानेन यथा भोरुवस्व इति दिग्बन्धः तत्र संविदात्मकतया विमर्शनं भेदलक्षणानाम् अपसारणं विघ्नोत्पादनम् और संविदात्मकतया अर्थात सर्वत्र संविदा सम्पूर्णं भवति एवं विमर्शः दिग्बन्धः भवति वेदिका हृदय पद्मकर्णिका चिन्मयी वसति तत्र देवता यो हि तद्यजन कर्म कर्मठ तस्य पाशभिदुरस्तभैरवः हृदय पद में तत्र बहिः यथा वेदिकादौ शिवचैत्य और मण्डलादौ तत्र गमनं न भवति स्वाभ्यन्तरे स्वहृदये हृदयपद्मस्य कर्णिका भवति वेदिका तस्मिन् चिन्मयी अर्थात चैतन्यात्मिका देवता तत्र निवसति यो हि तत् यजन कर्मठः यो यः स्वहृदये प्रतिष्ठितां भगवती चिन्मयीं आराधयति तस्य कर्मसु तस्य पूजा कर्मसु यः कर्मठः तस्य पाशभिदुरः भैरवः स्वयं तस्य पाशान् तस्य अविद्या कामकर्म इत्यादि पाशान् स्वयं भिनत्ति स्वयं तस्य पाशभिदुरः स भैरवः स्वयं तेन किमपि न करणीयम् विश्वभेद दिशुवा विकल्पधी लक्षणा भवति विघ्नसन्ततिः उपरि याः मन्दिरादौ प्रवेशसमये भेदलक्षणविपक्षसङ्कटानां तारणं परमे आत्मरक्षणं यत् प्रोक्तं तद्भवति मन्दिरादौ प्रवेशे यथा वामपार्ष्णिघात वामाङ्गसङ्कोचनपूर्वकं मन्दिरादौ शिवायतने प्रवेशः भवति तद्भवति और हृदय पद्मकर्णिकायां चिन्मयी देवतायाः यजन कर्मसु यद्भवति तत्र विघ्नानि सन्ति विश्वभेद विभवा विकल्पधी लक्षणा अर्थात मायीयमलः भिन्न वेद्य पदार्थ हेतुः यत् मायीयमलं भवति तदुत्था भवन्ति विघ्नानि विघ्नानां सन्ततिः निर्विकल्प निजधाम अविश्रमस्तन्निराकरणमत्र कीर्तितम् तेषां सन्तति यदि विघ्नानां
एकस्मिन् शास्त्रे लिखितं विघ्नेभ्यः तर्हि एव अस्माभिः बलिः दीयते। यत् विघ्नानाम् उत्सादनं यत् काकादिभ्यः काकेभ्यो दधिरक्षतां मानवकादय लघुहस्ताः काकान् चाटयन्ति तदुद्विघ्नानाम् उच्चाटनं न शक्यते। अतएव विघ्न आगमशास्त्रे विघ्नानां कृते बलिदानं दीयते। ते विश्वभेदविभवा मायिकगुणोत्थिताः विकल्पधीलक्षणाः विघ्नसन्ततिः भवति ते निर्विकल्पनिजधामविष्टमः तन्निराकरणमत्र केतितम्। विघ्नानां निराकरणेन विकल्प यथा प्रज्ञां कुर्वीत ब्राह्मणः तत्र प्रज्ञा इति पदस्य कुवर्थः सजातीय प्रवाह विजातीय तिरस्कार रूपिणी प्रज्ञां कुर्वीत। सजातीय प्रवाह किं निर्विकल्प निज धाम विष्टमः तत्र सजातीय विभाव सजातीय प्रवाह विश्वभेद विकल्प धीलक्षणा विघ्नानां तस्य विजातीय तिरस्कारः। तो अस्य नाम भवति निजधाम विश्रमणं यत्र निर्विषय बोधलक्षणः स्वात्मसंवरवतिष्ठते निशं तत्त्वजालकमिदं शिवावधि क्षमामुखं सकलमासनं मतम्। तो हृदय कमल पद्म कर्णिकायां चिन्मयी यत्र चिन्मयी देवता निवसति तत्र भवति मंडलम यजनम तत्र यजनम याय तत्र यजनम यजने निरतः तस्य भैरवः स्वयं तस्य पाशान् भिनत्ति और विश्ववेद भेद प्रथा मय प्रसराणां मायीय मलोत्थितानां विकल्पधी लक्षणानां विघ्नसन्ततीनां निराकरणं भवति निर्विकल्प निजधाम विष्टमेन। तदनन्तरं यत्र निर्विषयबोधलक्षणाः यः निर्विषय अर्थात निर्विषय विषयवर्ज्यबोधः चैत्यवर्ज्यचिन्मात्रलक्षणः यत्र स्वात्मशम्भुः अनिशं सदैव सततोदितः स्वात्मशम्भुः यत्र अवतिष्ठते तत्त्वजालकमिदं शिवावधि। एवं आरभ्य पृथिवीमारभ्य शिवपर्यन्तं क्षमामुखं सकलमासनं मतं। यथा कर्मकाण्डे बाह्यार्चनादो उच्यते एवं षट्त्रिंशत्तत्त्वात्मके निजदेहमये महायोगपीठे निजेष्टदेवतां चिन्तयेत। अत्र निजेष्टदेवतां स्वहृदयकमलकर्णिकायां चिन्तयेत्। तो तत्र शम्भोः तत्त्वजालकमिदं शिवावधि क्षमामुखं सकलमासनम्। एवं विधः निर्विषयबोधलक्षणः शिवः क्व आहूयते तत्त्वजालक महायोगपीठे। महायोगपीठः किं शिवावधि क्षमामुखं शिवादि पृथिव्यन्तं तत्र आसनं भवति और आत्मतत्त्वगतयोरशुद्धयोः तत्र कर्म कारणात्मनोदयो शुद्ध तत्त्वलय भावनामयी शुद्धिरात्मकरयो परामता। आवाहनानन्तरं करशुद्धिः वर्तते। अत्र किञ्चित् विक्रमः तर्हि अपि शुद्धि आत्मकरयो परामता। ये आवाहनात् पूर्वमेव करादिशुद्धिः भवति किन्तु अत्र काचित् भिन्ना अन्यतमा पद्धतिः यत्र अनुसृत्य अमृतानन्दयोगिना चिद्विलास इति ये विरचितम् अस्य अग्रे श्वः अध्येष्यामः। तत्त्वजालकमिदं शिवावधि क्षमामुखं सकलमासनं मदम् आत्मतत्त्वगतयोरशुद्धयोः अत्र कर्मकरणात्मनोर्गयोः। आत्मतत्त्वे या काचन शुद्धयः सन्ति तेन कर्मकारणात्मनयोः शुद्धतत्त्वलय भावना शुद्धतत्त्वं भवति शुद्धविद्यामारभ्य शिवपर्यन्तं तत्र भावनामयी शुद्धिः आत्मकरयोः करशुद्धिः भवति। यदि अम्मां सौ इत्यादि मन्त्रपूर्वकं हस्तयोः शुद्धिर्भवति एवमेव कालशुद्धिः आत्मशुद्धिः एवं परापूजायाम् एवं भवति। ये परापूजा सः किञ्चित् स्थूलतरा पूजा वर्तते। ये बाह्यपूजायाः संस्कारान् अवलम्ब्य एव पारमार्थिकी पूजा परापूजा कथं क्रियते इति अस्मिन् चिद्विलासकाव्ये अतीव सुष्ठुतया प्रतिपादितम्। अस्मिन् षट्त्रिंशत् परिमिताः श्लोकाः सन्ति। षट्त्रिंशत् तत्त्वानां संख्यापि वर्तते। एवं षट्त्रिंशत् तत्त्वानां संख्यां पुरस्कृत्य मन्ये अस्य पाठेनैव अंतर्मुख जनाः साधकाः अंतर्मुखः जायते और यथोक्त परापूजायाः यथोक्तं फलं प्राप्नोति।
द्वैतावता विरमामः अद्य किंचित विलंब आ जाता है। ओम नमो हम पदार्थाय लोकानाम सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासे नारायण कमलेभ्यो नमो नमः नारायण Yemunats. Lamai no to then it's for that you know my paper the Bible don't say so.